नमस्ते सुरषेयेश महापुरुष पूर्वज भवन्तु सर्वाः पुण्याख्या निमित्ताः शोभनामिधाः वस्त्रसाराभयं विष्णो तपदा च समागतः साधयामो विमानन्दे प्रसादं करुणो भवान् साहाय्यं सर्ववृक्षास्ते कुर्वन्तदवशासनात् शान्तविचारिभूतानि निःस्पृहात्माभिरेव दो अपाये प्रयाद्वज्रदित्राविघ्नं पुनः पुनः पृष्ठे जनन्तगो यादो गदावां सुरक्षतो वेङ्कटक्षेतरे पार्श्वे यदेदाहार्वादसिद्धये एषा गच्छन्तु जास्माभिः प्रसादाः तव सर्वतः श्रियकान्ताय कल्याणनिधये निदेक्षिणाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। कालय गोविंद शेषाचलपति गोविंद पालय गोविंद शेषाचलपति गोविंद पालय गोविंद शेषाचलपति गोविंद वेंकटरमण सकटहर